कृतसीता परित्यागः स रत्नाकरमेखलाम् बुभुजे पृथिवीपालः पृथिवीमेव केवलाम्। कृतेति कृतसीतापरित्यागः सः पृथिवीपालः रामः रत्नाकरः एव मेखला यस्यास्तां सार्णवाम् इत्यर्थः केवलाम् एकाम् इत्यर्थः पृथिवीमेव बुभुजे भुक्तवान् न तु पार्थिवीम् इत्यर्थः सापि रत्नखचितमेखला पृथिव्याः कान्तासमाधिः यज्यते। रामस्य स्त्रियन्तरपरिग्रहः नास्तीति श्लोकाभिप्रायः। लवणेन विलुप्तेज्याः तामिश्रेण तमभ्ययुः मुनयो यमुनाभाजः शरण्यं शरणार्थिनः। लवणेनेति लवणेन लवणाख्येन तामिश्रेण तमिश्राचारिणा रक्षसा इत्यर्थः। विलुप्तेज्याः लुप्तयागक्रियाः अत एव शरणार्थिनः रक्षणार्थिनः यमुनाभाजः यमुनातीरवासिनः मुनयः शरण्यं शरणार्हं रक्षणसमर्थं तं रामं रक्षितारम् अभ्ययुः प्राप्ताः यातेः लङ्। अवेक्ष्य रामं ते तस्मिन् न प्रजह्रुस्वतेजसा त्राणाभावे हि शापास्त्राः कुर्वन्ति तपसो व्ययम्। अवेक्ष्येति ते मुनयः रामम् अवेक्ष्य रक्षितारम् इति शेषः। तस्मिन् लवणे स्वतेजसा शापरूपेण न प्रजह्रुः तथा हि त्रायत इति त्राणं रक्षकं कर्तरि ल्युट् तदभावे शाप एव अस्त्रं येषां ते शापास्त्राः सन्तः तपसः व्ययं कुर्वन्ति। शापादानात् तपसः व्ययः इति प्रसिद्धेः। प्रतिशुश्रावकाकुत्स्थः तेभ्यो विघ्नप्रतिक्रियाम् धर्मसंरक्षणार्थैव प्रवृत्तिर्भुवि शार्ङ्गिणः। प्रतीति काकुत्स्थः रामः तेभ्यः मुनिभ्यः विघ्नप्रतिक्रियां लवणवधरूपां प्रतिशुश्राव प्रतिजज्ञे तथा हि भुवि शार्ङ्गिणः विष्णोः प्रवृत्तिः रामरूपेणावतरणं धर्मसंरक्षणमेव अर्थः प्रयोजनं यस्यास्सा तथैव। ते रामाय वधोपायम् आचख्युर्विबुधद्विषः दुर्जयो लवणशूली विशूलः प्रार्थ्यतामिति। त इति ते मुनयः रामाय विबुधद्विषः सुरारेः लवणस्य वधोपायम् आचख्युः। लुनातीति लवणः नन्द्यादित्वात् ल्युः तत्रैव निपातनात् णत्वं। लवणः शूली शूलवान् दुर्जयः अजेयः किन्तु विशूलः शूलरहितः प्रार्थ्यताम् अभिगम्यताम् याज्ञायामभिमाने च प्रार्थना कथ्यते बुधैः इति केशवः। आदिदेशाथ शत्रुघ्नं तेषां क्षेमाय राघवः करिष्यन्निव नामास्य यथार्थमरिनिग्रहात्। आदिदेशेति अथ तेषां मुनीनां क्षेमाय क्षेमकरणाय राघवः रामः शत्रुघ्नम् आदिदेश अत्र उत्प्रेक्ष्यते। अस्य शत्रुघ्नस्य नाम अरिनिग्रहणात् शत्रुहननाद्धेतोः यथाभूतः अर्थः यस्य तत् यथार्थं करिष्यन्निव शत्रून् हन्ति इति शत्रुघ्नः अमनुष्यकर्तृके च इति चकारात् कृतघ्नशत्रुघ्नादयः सिद्धाः इति दुर्गसिंहः। पाणिनीयेऽपि बहुलग्रहणात् यथेष्टसिद्धिः कृच्चल्युटो बहुलम् इति। रामस्य स्वयम् अप्रयाणे हेतुम् आह। यः कश्चन रघूणां हि
परमेकः परन्तपः अपवाद इवोत्सर्गम् व्यावर्तयितुमीश्वरः य इति हि यस्मात् परान् शत्रून् तापयतीति परन्तपः द्विषत्परयोस्तापेः इति खच् प्रत्ययः खचि ह्रस्वः इति ह्रस्वः रघूणां मध्ये यः कश्चन एकः अपवादः विशेषशास्त्रम् उत्सर्गं सामान्यशास्त्रम् इव परं शत्रुं व्यावर्तयितुं बाधितुम् ईश्वरः समर्थः अतः शत्रुघ्नमेव आदिदेश इति पूर्वेण अन्वयः अग्रजेन प्रयुक्ताशीः ततो दाशरथी रथी ययौ वनस्थलीः पश्यन् पुष्पिताः सुरभीरभीः अग्रजेनेति ततः अग्रजेन रामेण प्रयुक्ताशीः कृताशीर्वादः रथी रथिकः अभीः निर्भीकः दाशरथिः पुष्पाणि सञ्जातानि यासां ताः पुष्पिताः सुरभीः आमोदमानाः वनस्थलीः पश्यन् ययौ रामादेशादनुगता सेना तस्यार्थसिद्धये पश्चादध्ययनार्थस्य धातोरधिरिवाभवत् रामेति रामादेशात् अनुगता सेना तस्य शत्रुघ्नस्य अध्ययनम् अर्थः अभिधेयः यस्य तस्य धातोः इङ् अध्ययने इत्यस्य धातोः पश्चात् अधिः अध्युपसर्गः इव अर्थसिद्धये प्रयोजनसाधनाय इत्येकत्र अन्यत्र अभिधेयसाधनाय अभवत् अर्थोभिधेयरैवस्तु प्रयोजननिवृत्तिषु इत्यमरः यथा इगिकौ अध्युपसर्गं न व्यभिचरतः इति न्यायेन अध्युपसर्गः स्वयमेव अर्थसाधकस्य धातोः सन्निधिमात्रेण उपकरोति सेनापि तस्य तद्वत् इति भावः आदिष्टवर्त्मा मुनिभिः स गच्छन् स्तपतां वरः विरराजरथपृष्ठैः वालखिल्यैरिवांशुमान् आदिष्टेति रथपृष्ठैः रथाग्रगामिभिः पृष्ठोग्रगामिनि इति निपातः मुनिभिः पूर्वोक्तैः आदिष्टवर्त्मा निर्दिष्टमार्गः गच्छन् तपतां देदीप्यमानानां मध्ये वरः श्रेष्ठः सः शत्रुघ्नः वालखिल्यैः मुनिभिः अंशुमान् सूर्यः इव विरराज तेऽपि रथपृष्ठाः इत्यनुसन्धेयम् तस्य मार्गवशादेका बभूव वसतिर्यतः रथस्वनोत्कण्ठमृगे वाल्मीकीये तपोवने तस्येति यतः गच्छतः इण्धातोः शत्रुप्रत्ययः तस्य शत्रुघ्नस्य मार्गवशात् रथस्वने उत्कण्ठाः उद्ग्रीवाः मृगाः यस्मिन् तस्मिन् वाल्मीकीये वाल्मीकिसम्बन्धिनि वृद्धाच्छः इति छप्रत्ययः तपोवने एका वसतिः रात्रिः बभूव तत्र एकां रात्रिम् उषितः इत्यर्थः वसति रात्रिवेश्मनोः इत्यमरः तं ऋषिः पूजयामास कुमारं क्लान्तवाहनम् तपः प्रभावसिद्धाभिः विशेषप्रतिपत्तिभिः तमिति क्लान्तवाहनं श्रान्तयुग्यं तं कुमारं शत्रुघ्नं ऋषिः वाल्मीकिः तपप्रभावसिद्धाभिः विशेषप्रतिपत्तिभिः उत्कृष्टसम्भावनाभिः पूजयामास तस्यामेवास्य यामिन्याम् अन्तर्वत्नी प्रजावती सुतावसूतसम्पन्नौ कोशदण्डाविवक्षितिः तस्यामिति
तस्यामेव यामिन्यां रात्रौ अस्य शत्रुघ्नस्य अन्तः अस्य अस्तीति अन्तर्वत्नी गर्भिणी अन्तर्वत्नी च गर्भिणी इत्यमरः अन्तर्वत्पतिवतोर्नुक् इति ङीप् नुगागमश्च प्रजावती भ्रातृजाया सीता क्षितिः सम्पन्नौ समग्रौ कोशदण्डौ इव सुतौ असूत सन्तानश्रवणात् भ्रातुः सौमित्रिः सौमनस्यवान् प्राञ्जलिर्मुनिमामन्त्र्य प्रातर्युक्तरथो ययौ सन्तानेति भ्रातुः ज्येष्ठस्य सन्तानश्रवणात् हेतोः सौमनस्यवान् प्रीतिमान् सौमित्रिः शत्रुघ्नः प्रातः युक्तरथः सज्जरथः सन् प्राञ्जलिः कृताञ्जलिः मुनिम् आमन्त्र्य आपृच्छ्य ययौ स च प्रापमधूपघ्नम् कुम्भीनस्याश्च कुक्षिजः वनात् करमिवादाय सत्वराशिमुपस्थितः स चेति सः शत्रुघ्नश्च मधूपघ्नं नाम लवणपुरं प्राप कुम्भीनसी नाम रावणस्वसा तस्याः कुक्षिजः पुत्रः लवणश्च वनात् करं बलिम् इव सत्त्वानां प्राणिनां राशिम् आदाय उपस्थितः प्राप्तः धूमधूम्रो वसागन्धी ज्वाला बभ्रुशिरोरुहः क्रव्याद्गणपरीवारः चिताग्निरिव जङ्गमः धूमेति किम्भूतः लवणः धूम इव धूम्रः कृष्णलोहितवर्णः धूम्रधूमलो कृष्णलोहिते इत्यमरः वसागन्धः हृन्मेदोगन्धः सः अस्य अस्तीति वसागन्धी हृन्मेदस्तु वपा वसा इत्यमरः ज्वालाः इव बभ्रवः पिशङ्गाः शिरोरुहाः केशाः यस्य सः तथोक्तः विपुले नकुले विष्णौ बभ्रुस्यात् पिङ्गले त्रिषु इत्यमरः क्रव्यम् मांसम् अदन्तीति क्रव्यादः राक्षसाः तेषां गणः एव परीवारः यस्य सः तथोक्तः अत एव जङ्गमः चरिष्णुः चिताग्निरिव स्थितः कृशानुपक्षे धूमैः धूम्रवर्णः ज्वालाः एव शिरोरुहाः क्रव्यादः गुर्ध्रादयः इत्यनुसन्धेयम् अपशूलं तमासाद्य लवणं लक्ष्मणानुजः रुरोधसम्मुखीनो हि जयो रन्ध्रप्रहारिणाम् अपशूलमिति लक्ष्मणानुजः शत्रुघ्नः अपशूलं शूलरहितं तं लवणम् आसाद्य रुरोध तथा हि रन्ध्रप्रहारिणां रन्ध्रप्रहरणशीलानाम् अपशूलतैव अत्र रन्ध्रम् जयः सम्मुखीनो हि सम्मुखस्य दर्शनो हि यथामुखसम्मुखस्य दर्शनः खः इति खप्रत्ययः अधिकारलक्षणार्थस्तु दुर्लभ एव नातिपर्याप्तमालक्ष्य मत्कुक्षेरद्य भोजनम् दिष्ट्या त्वमसि मे धात्रा भीतेनेवोपपादितः इति सन्तर्ज्य शत्रुघ्नम् राक्षसस्तज्जिघांसया प्रांशुमुत्पाटयामास मुस्तास्तम्भमिव द्रुमम् नेति इतीति युग्मम् राक्षसः लवणः अद्य मत्कुक्षेः भुज्यत इति भोजनम् भोज्यम् मृगादिकम् नातिपर्याप्तम् अनतिसमग्रम् आलक्ष्य दृष्ट्वा भीतेनेव धात्रा दिष्ट्या भाग्येन मे त्वम् उपपादितः कल्पितोऽसि इति शत्रुघ्नं सन्तर्ज्य तस्य शत्रुघ्नस्य जिघांसया हन्तुम् इच्छया प्रांशुम् उन्नतम् द्रुमम् मुस्तास्तम्भमिव अक्लेशेन उत्पाटयामास
सौमित्रेर्निशितैर्बाणैः अन्तराशकलीकृतः गात्रं पुष्परजः प्राप न शाखी नैरृतेरितः सौमित्रेरिति नैरृतेरितः रक्षप्रेरितः शाखी अंतरा मध्ये निशितैः बाणैः शकलीकृतः सन् सौमित्रेः शत्रुघ्नस्य गात्रं न प्राप किन्तु पुष्परजः प्राप विनाशात्तस्य वृक्षस्य रक्षस्तस्मै महोपलम् प्रजिघाय कृतान्तस्य मुष्टिं पृथगिव स्थितम् विनाशादिति रक्षः लवणः तस्य विनाशात् हेतोः महोपलं महान्तं पाषाणं पृथक् स्थितं कृतान्तस्य यमस्य मुष्टिम् इव मुष्टिशब्दः द्विलिङ्गः तस्मै शत्रुघ्नाय प्रजिघाय प्रहितवान् ऐन्द्रमस्त्रम् उपादाय शत्रुघ्नेन सताडितः सिकतात्वादपि पराम् प्रपेदे परमाणुताम् ऐन्द्रमिति सः महोपलः शत्रुघ्नेन ऐन्द्रम् इन्द्रदेवताकम् अस्त्रम् उपादाय ताडितः अभिहतः सन् सिकताभावादपि पराम् परमाणुताम् प्रपेदे यतः अणुर्नास्ति सः परमाणुः इत्याहुः तमुपाद्रवदुद्यम्य दक्षिणम् दोर्निशाचरः एकताल इवोत्पात पवन प्रेरितो गिरिः तमिति निशाचरः राक्षसः दक्षिणम् दोः ककुद्दोषणि इति भगवतः भाष्यकारस्य प्रयोगात् दोषशब्दस्य नपुंसकत्वं द्रष्टव्यम् भुजबाहो प्रवेष्टो दोः इति पुंलिङ्गसाहचर्यात् पुंस्त्वं च तथा च प्रयोगः दोषं तस्य तथाविधस्य भजते इति सव्येतरं बाहुम् उद्यम्य एकः तालः तदाख्यवृक्षः यस्मिन् सः एकतालः उत्पातपवनेन प्रेरितः गिरिरिव तं शत्रुघ्नम् उपाद्रवत् अभिद्रुतः कार्ष्णेन पत्रिणा शत्रुः स भिन्नहृदयः पतन् आनिनाय भुवः कम्पम् जहाराश्रमवासिनाम् कार्ष्णेनेति सः शत्रुः लवणः कार्ष्णेन वैष्णवेन पत्रिणा बाणेन उक्तं च रामायणे एवमेष प्रजनितो विष्णोस्तेजोमयः शरः इति विष्णुर्नारायणः कृष्णः इत्यमरः भिन्नहृदयः पतन् भुवः कम्पम् आनिनाय आनीतवान् देहभारात् इत्यर्थः आश्रमवासिनां कम्पं जहार तन्नाशात् अकुतोभयाः बभूवुः इत्यर्थः वयसाम् पङ्क्तयः पेतुः हतस्योपरि विद्विषः तत्प्रतिद्वन्द्विनो मूर्ध्नि दिव्याः कुसुमवृष्टयः वयसामिति हतस्य विद्वेष्टीति विद्विट् तस्य विद्विषः राक्षसस्य उपरि वयसां पक्षिणां पङ्क्तयः पेतुः तत्प्रतिद्वन्द्विनः शत्रुघ्नस्य मूर्ध्नि तु दिव्याः कुसुमवृष्टयः पेतुः स हत्वा लवणम् वीरः तदा मेने महौजसः भ्रातुः सोदर्यमात्मानम् इन्द्रजित्वधशोभिनः स इति सः वीरः शत्रुघ्नः लवणं हत्वा तदा आत्मानं महौजसः महाबलस्य इन्द्रजिद्वधेन शोभिनः भ्रातुः लक्ष्मणस्य समानोदरे शयितं सोदर्यम् एकोदरं मेने सोदराद्यः इति यप्रत्ययः तस्य संस्तूयमानस्य चरितार्थैस्तपस्विभिः
शुशुभे विक्रमोदग्रम् व्रीडयावनतं शिरः। तस्येति चरितार्थैः कृतार्थैः कृतकार्यैः तपस्विभिः संस्तूयमानस्य तस्य शत्रुघ्नस्य विक्रमेण उदग्रम् उन्नतं व्रीडया लज्जया अवनतं शिरः शुशुभे विक्रान्तस्य लज्जैव भूषणम् इति भावः। उपकूलं सकालिन्द्याः पुरीं पौरुषभूषणः निर्ममे निर्ममोऽर्थेषु मधुरां मधुराकृतिः। उपकूलमिति पौरुषभूषणः अर्थेषु विषयेषु निर्ममः निस्पृहः मधुराकृतिः सौम्यरूपः सः शत्रुघ्नः कालिन्द्याः यमुनायाः उपकूलं कूले विभक्त्यर्थे अव्ययीभावः मधुरां नाम पुरीं निर्ममे निर्मितवान्। या सौराज्यप्रकाशाभिः बभौ पौरविभूतिभिः स्वर्गाभिष्यन्दवमनं कृत्वेवोपनिवेशिता। येति या पूः शत्रुघ्नः शोभनः राजा यस्याः पुरः सा सुराज्ञी सुराज्ञ्याः भावः सौराज्यम् तेन प्रकाशाभिः प्रकाशमानाभिः पौराणां विभूतिभिः ऐश्वर्यैः स्वर्गस्य अभिष्यन्तः अतिरिक्तजनः तस्य वमनम् आहरणं कृत्वा उपनिवेशिता उपस्थापिता इव बभौ। अत्र कौटिल्यः भूतपूर्वम् अभूतपूर्वं वा जनपदं परदेशप्रवाहेण स्वदेशाभिष्यन्तवमनेन वा निवेशयेत् इति। तत्र सौधगतः पश्यन् यमुनां चक्रवाकिनीं हेमभक्तिमतीं भूमेः प्रवेणीमिव पिप्रिये। तत्रेति तत्र मथुरायां सौधगतः हर्म्यारूढः सः चक्रवाकिनीं चक्रवाकवतीं यमुनां हेमभक्तिमतीं सुवर्णरचनावतीं भूमेः प्रवेणीं वेणीम् इव वेणिः प्रवेणी वेणिः प्रवेणी इत्यमरः पश्यन् पिप्रिये प्रीतः प्रीङ् प्रीणने इति धातोः दैवादिकात् लिट्। सम्प्रति रामसन्तानवृत्तान्तम् आह। सखा दशरथस्यापि जनकस्य च मन्त्रकृत् सञ्चस्कारो भयप्रीत्या मैथिलेयौ यथाविधि। सखेति दशरथस्य जनकस्य च सखा मन्त्रकृत् मन्त्रद्रष्टा सह वाल्मीकिरपि सुकर्म पाप मन्त्रपुण्येषु क्रियः इति क्विप् उभयोः दशरथजनकयोः प्रीत्या स्नेहेन मैथिलीयौ मैथिलीपुत्रौ यथाविधि यथाशास्त्रं सञ्चस्कार संस्कृतवान् जातकर्मादिभिः इति शेषः। स तौ कुशलवोन्मृष्टगर्भक्लेदौ तदाख्यया कविः कुशलवावेव चकार किल नामतः। स इति सः कविः वाल्मीकिः कुशैः दर्भैः लवैः गोपुच्छलोमभिः लवः लवणकिञ्जल्कपक्ष्मगोपुच्छलोमसु इति वैजयन्ती उन्मृष्टः गर्भक्लेदः गर्भोपद्रवः ययोस्तौ कुशलवोन्मृष्टगर्भक्लेदौ तौ मैथिलेयौ तेषां कुशानां च लवानां च आख्यया नामतः नाम्ना यथासङ्ख्यं कुशलवौ एव चकार किल कुशोन्मृष्टः कुशः लवोन्मृष्टः लवः। साङ्गं च वेदमध्याप्य किञ्चिदुत्क्रान्तशैशवौ स्वकृतिं गापयामास कविप्रथमपद्धतिम्। साङ्गमिति किञ्चित् उत्क्रान्तशैशवौ अतिक्रान्तबाल्यौ तौ साङ्गं च वेदम् अध्याप्य
कवीनां प्रथमपद्धतिं कविताबीजम् इत्यर्थः। स्वकृतिं काव्यं रामायणाख्यं गापयामास। गापयतेः लिट् शब्दकर्मत्वात् गतिबुद्धि इत्यादिना द्विकर्मकत्वम्। रामस्य मधुरं वृत्तं गायन्तौ मातुरग्रतः तद्वियोगव्यथां किञ्चित् शिथिलीचक्रतुः सुतौ। रामस्येति तौ सुतौ रामस्य वृत्तं मातुः अग्रतः मधुरं गायन्तौ तद्वियोगव्यथां रामविरहवेदनां किञ्चित् शिथिलीचक्रतुः। इतरेऽपि रघोर्वंश्याः त्रयस्त्रेताग्नितेजसः तद्योगात्पतिवत्नीषु पत्नीश्वासन् द्विसूनवः। इतरेऽपीति रघोः वंश्याः वंशे भवाः त्रेता इत्यग्नयः त्रेताग्नयः तेषां तेजः इव तेजः येषां ते त्रेताग्नितेजसः। इतरे रामादन्ये त्रयः भरतादयोऽपि तद्योगात् तेषां योगात् भरतादिसम्बन्धात् पतिवत्नीषु भर्तृमतीषु जीवत्पतिकासु ख्यातिमतीष्वित्यर्थः। पतिवत्नी सभर्तृका इत्यमरः। अन्तर्वत्पतिवतोः नुक् इति ङीप्रत्ययः नुगागमश्च। पत्नीषु द्विसूनवः आसन्। द्वौ द्वौ सूनू येषां ते द्विसूनवः इति विग्रहः। क्वचित् संख्याशब्दस्य वृत्तिविषये वीप्सार्धत्वं सप्तपर्णादिवत्। शत्रुघातिनिशत्रुघ्नः सुबाहौ च बहुश्रुते मधुरा विदिशे सून्वोः निदधे पूर्वजोत्सुकः। शत्रुघातिनीति पूर्वजोत्सुकः ज्येष्ठप्रियः शत्रुघ्नः बहुश्रुते शत्रुघातिनि सुबाहौ च तन्नामकयोः सून्वोः मधुरा च विदिशा च ते नगर्यो निदधे निधाय गतः इत्यर्थः। भूयस्तपोव्ययो मा भूत् वाल्मीकेरिति सोऽत्यगात् मैथिलीतनयोद्गीतनिस्पन्दमृगमाश्रमम्। भूय इति सः शत्रुघ्नः मैथिलीतनययोः कुशलवयोः उद्गीतेन निस्पन्दमृगं गीतप्रियतया निश्चलहरिणं वाल्मीकेः आश्रमं भूयः पुनरपि तपोव्ययः संविधानकरणार्थं तपोहानिः माभूदिति हेतोः अत्यगात् अतिक्रम्य गतः इत्यर्थः। वशी विवेश चायोध्यां रथ्या संस्कारशोभिनीं लवणस्य वधात् पौरैः ईक्षितोऽत्यन्तगौरवम्। वशीति वशी सः लवणस्य वधात् हेतोः पौरैः पौरजनैः अत्यन्तं गौरवं यस्मिन् कर्मणि तत् तथा ईक्षितः सन् रथ्यासंस्कारैः तोरणादिभिः शोभते या ताम् अयोध्यां विवेश च। स ददर्श सभामध्ये सभासद्भिरुपस्थितम् रामं सीतापरित्यागात् असामान्यपतिं भुवः। स इति सः शत्रुघ्नः सभामध्ये सभासद्भिः सभ्यैः उपस्थितं सेवितं सीतापरित्यागात् भुवः असामान्यपतिम् असाधारणपतिं रामं ददर्श। तमभ्यनन्दत्प्रणतम् लवणान्तकमग्रजः कालनेमिवधात् प्रीतः तुराषाडिव शार्ङ्गिणम्। तमिति अग्रजः रामः लवणस्य अन्तकं हन्तारं प्रणतं तं शत्रुघ्नं कालनेमिः नाम राक्षसः तस्य
वधात् प्रीतः त्वरं वेगं सहते इति तुराशाट् इन्द्रः छन्दसि सहः इति द्विप्रत्ययः यद्वा सहतेः निचि कृते साहयतेः क्विप् अन्येषामपि दृश्यते इति पूर्वपदस्य दीर्घः सहेस्साडस्सः इति षत्वं शार्ङ्गिणम् उपेन्द्रमिव अभ्यनन्दत् सपृष्टः सर्वतो वार्तम् आख्यद्राज्ञेन सन्ततिम् प्रत्यर्पयिष्यतः काले कवेराद्यस्य शासनात्। स इति सः शत्रुघ्नः पृष्टः सन् सर्वतः वार्तं कुशलं राज्ञे रामाय आख्यत् आख्यातवान्। चक्षिङो लुङ् चक्षिगख्याय् इति ख्यायादेशः अस्यति वक्ति इत्यङ् आतोलोप इति च इति आकारलोपः ख्यातेर्वा लुङ् सन्ततिं कुशलवयोः उत्पत्तिं नाख्यत् कुतः काले अवसरे प्रत्यर्पयिष्यतः आद्यस्य कवेः वाल्मीकेः शासनात्। अथ जानपदो विप्रः शिशुमप्राप्तयौवनम् अवतार्याङ्कशय्यास्थम् द्वारिचक्रन्दभूपतेः। अथेति अथ जनपदे भवः जानपदः विप्रः कश्चिदिति शेषः अप्राप्तयौवनं शिशुं मृतम् इति शेषः भूपतेः रामस्य द्वारि अङ्कशय्यास्थं यथा तथा अवतार्य अङ्कस्थत्वेनैव अवरोप्य चक्रन्द चुक्रोश। शोचनीयासि वसुधे या त्वं दशरथाच्युता रामहस्तमनुप्राप्य कष्टात् कष्टतरं गता। शोचनीयेति हे वसुधे दशरथात् च्युता या त्वं रामहस्तम् अनुप्राप्य कष्टात् कष्टतरं गता सती शोचनीया असि। श्रुत्वा तस्य शुचो हेतुं गोप्ता जिह्राय राघवः न ह्यकालभवो मृत्युः इक्ष्वाकुपदमस्पृशत्। श्रुत्वेति गोप्ता रक्षकः राघवः तस्य विप्रस्य शुचः शोकस्य हेतुं पुत्रमरणरूपं श्रुत्वा जिह्राय लज्जितः कुतः हि यस्मात् अकालभवः मृत्युः इक्ष्वाकूणां पदं राष्ट्रं नास्पृशत् वृद्धे जीवति यवीयान् न म्रियते इत्यर्थः। स मुहूर्तं क्षमस्वेति द्विजमाश्वास्य दुःखितं यानं सस्मारकौबेरं वैवस्वतजिगीषया। स इति सः रामः दुःखितं द्विजं मुहूर्तं क्षमस्व इत्याश्वास्य वैवस्वतस्य अन्तकस्यापि जिगीषया जेतुम् इच्छया कौबेरं यानं पुष्पकं सस्मार। आत्तशस्त्रस्तदध्यास्य प्रस्थितः स रघूद्वहः उच्चचारपुरस्तस्य गूढरूपा सरस्वती। आत्तेति सः रघूद्वहः रामः आत्तशस्त्रः सन् तत् पुष्पकम् अध्यास्य प्रस्थितः अथ तस्य पुरः गूढरूपा सरस्वती अशरीरा वाक् उच्चचार उद्बभूव। राजन् प्रजासुते कश्चित् अपचारः प्रवर्तते तमन्विष्य प्रशमयेः भवितासि ततः कृती। राजन्निति हे राजन् ते प्रजासु कश्चित् अपचारः वर्णधर्मव्यतिकरः प्रवर्तते तम् अपचारम् अन्विष्य प्रशमयेः ततः कृति कृतकृत्यः भवितासि भविष्यसि। इत्याप्तवचनाद् रामः विनेष्यन् वर्णविक्रियाम्
दिशः पपातपत्रेण वेगनिष्कम्पकेतुना। इति आप्तवचनात् रामः वर्णविक्रियां वर्णापचारं विनेष्यन् अपनेष्यन् वेगेन निष्कम्पकेतुना पत्रेण वाहनेन पुष्पकेण पत्रं वाहनपक्षयोः इत्यमरः दिशः पपात धावति स्म। अथ धूमाभिताम्राक्षम् वृक्षशाखावलम्बिनम् ददर्श कञ्चिदैक्ष्वाकः तपस्यन्तमधोमुखम्। अथेति अथ इक्ष्वाकुवंशप्रभवः ऐक्ष्वाकः रामः कोपधात् अण् इत्यणिकृते दाण्डिनायन इत्यादिना उकारलोपनिपातः धूमेन पीयमानेन अभिताम्राक्षं वृक्षशाखावलम्बिनम् अधोमुखं तपस्यन्तं तपश्चरन्तं कञ्चित् पुरुषं ददर्श। पृष्टनामान्वयो राज्ञा स किलाचष्टधूमपः आत्मानं शम्बुकं नाम शूद्रं सुरपदार्थिनम्। पृष्टेति राज्ञा नाम च अन्वयश्च नामान्वयौ तौ पृष्टौ यस्य सः तथोक्तः धूमं पिबति इति धूमपः सुपि इति योगविभागात् कप्रत्ययः सः पुरुषः आत्मानं स्वरपदार्थिनं स्वर्गार्थिनम् अनेन प्रयोजनमपि पृष्टः इति ज्ञेयम्। शम्बुकं नाम शूद्रम् आचष्ट बभाषे किल। तपस्यनधिकारित्वात् प्रजानां तमघावहम् शीर्षच्छेद्यं परिच्छिद्य नियन्ता शस्त्रमाददे। तपसीति तपसि अनधिकारित्वात् प्रजानाम् अघावहं दुःखावहं तं शूद्रं शीर्षच्छेद्यं शीर्षच्छेदाद्यच्च इति यत्प्रत्ययः परिच्छिद्य निश्चित्य नियन्ता रक्षको रामः शस्त्रम् आददे जग्राह। स तद्वक्त्रं हिमक्लिष्टकिञ्जल्कमिव पङ्कजम् ज्योतिष्कणाहतश्मश्रु कण्ठनालादपातयत्। स इति सः रामः ज्योतिष्कणैः स्फुलिङ्गैः आहतानि दग्धानि श्मश्रूणि यस्य तत् तस्य वक्त्रं हिमक्लिष्टकिञ्जल्कं पङ्कजमिव कण्ठः एव नालं तस्मात् अपातयत्। कृतदण्डस्वयं राज्ञा लेभे शूद्रः सतां गतिम् तपसा दुश्चरेणापि न स्वमार्गविलङ्घिना। कृतेति शूद्रः शम्बुकः राज्ञा स्वयं कृतदण्डः कृतशिक्षः सन् सतां गतिं लेभे दुश्चरेणापि स्वमार्गविलङ्घिना अनधिकारदुष्टेन इत्यर्थः। तपसा न लेभे अत्र मनुः राजभिः कृतदण्डास्तु कृत्वा पापानि मानवाः निर्मलाः स्वर्गमायान्ति सन्तः सुकृतिनो यथा इति। रघुनाथोऽप्यगस्त्येन मार्गसन्दर्शितात्मना महौजसा संयुयुजे शरत्काल इवेन्दुना। रघुनाथ इति रघुनाथोऽपि मार्गसन्दर्शितात्मना महौजसा अगस्त्येन इन्दुना शरत्कालः इव संयुयुजे सङ्गतः। इन्दावपि विशेषणं योज्यं रघुनाथ इत्यत्र क्षुभ्नादित्वात् नत्वाभावः। कुम्भयो निरलङ्कारम् तस्मै दिव्यपरिग्रहम् ददौ दत्तं समुद्रेण पीतेनेवात्मनिष्क्रयम्। कुम्भेति कुम्भयोनिः अगस्त्यः पीतेन समुद्रेण आत्मनिष्क्रयम् इव आत्ममोचनमूल्यमिव
दत्तम् अत एव परिगृह्यते इति व्युत्पत्त्या दिव्यपरिग्रहः दिव्यानां परिग्राह्यः इत्यर्थः। तम् अलङ्कारं तस्मै रामाय ददौ। तं दधन् मैथिलीकण्ठ निर्व्यापारेण बाहुना पश्चान्निववृते रामः प्राक्परासुर्द्विजात्मजः। तमिति मैथिलीकण्ठनिर्व्यापारेण बाहुना तम् अलङ्कारं दधत् रामः पश्चात् निववृते निवृत्तः परासुः मृतः द्विजात्मजः प्राक् रामात्पूर्वं निववृते। तस्य पूर्वोदितां निन्दां द्विजः पुत्रसमागतः स्तुत्या निवर्तयामास त्रातुर्वैवस्वतादपि। तस्येति पुत्रसमागतः पुत्रेण संगतः द्विजः वैवस्वतात् अन्तकादपि त्रातुः रक्षकस्य भीत्रार्थानां भयहेतुः इत्यपादानात् पञ्चमी तस्य रामस्य पूर्वोदितां पूर्वोक्तां निन्दां स्तुत्या निवर्तयामास। तमध्वराय मुक्ताश्वं रक्षः कपिनरेश्वराः मेघाः सस्यमिवाम्भोभिः अभ्यवर्षन्नुपायनैः। तमिति अध्वराय अश्वमेधाय मुक्ताश्वं तं रामं रक्षःकपिनरेश्वराः सुग्रीवविभीषणादयः राजानश्च मेघाः अम्भोभिः सस्यमिव उपायनैः अभ्यवर्षन्। दिग्भ्यो निमन्त्रिताश्चैनम् अभिजग्मुर्महर्षयः न भौमान्येव धिष्ण्यानि हित्वा ज्योतिर्मयान्यपि। दिग्भ्य इति निमन्त्रिताः आहूताः महर्षयश्च भूम्याः सम्बन्धीनि भौमानि धिष्ण्यानि स्थानान्येव न धिष्ण्यं स्थाने गृहे भेग्नौ इत्यमरः किन्तु ज्योतिर्मयानि नक्षत्ररूपाणि धिष्ण्यान्यपि हित्वा दिग्भ्यः एनं रामम् अभिजग्मुः। उपशल्यनिविष्टैस्तैः चतुर्द्वारमुखी बभौ अयोध्यासृष्टलोकेव सद्यः पैतामही तनुः। उपेति चत्वारि द्वाराण्येव मुखानि यस्याः सा चतुर्द्वारमुखी अयोध्या उपशल्येषु ग्रामान्तेषु निविष्टैः ग्रामान्त उपशल्यं स्यात् इत्यमरः तैः महर्षिभिः सद्यः सृष्टलोकाः पितामहस्य इयं पैतामही तनुः मूर्तिरिव बभौ। श्लाघ्यस्त्यागोऽपि वैदेह्याः पत्युः प्राग्वंशवासिनः अनन्यजाने सैवासीत् यस्माज्जाया हिरण्मयी। श्लाघ्य इति वैदेह्याः त्यागोऽपि श्लाघ्यः वर्ण्यः एव कुतः यस्मात् प्राग्वंशः प्राचीनस्थूणः यज्ञशालाविशेषः तद्वासिनः नास्ति अन्या जाया यस्य तस्य अनन्यजानेः जायाया निङ् इति समासान्तः निङादेशः पत्युः रामस्य हिरण्मयी सौवर्णी दाण्डिनायन इत्यादिसूत्रेण निपातः सा निजा एव जाया पत्नी आसीत्। कविवाक्यमेतत्। विधेरधिकसंभारः ततः प्रववृते मखः आसन् यत्र क्रियाविघ्नाः राक्षसा एव रक्षिणः। विधेरिति ततः विधेः शास्त्रात् अधिकसंभारः अतिरिच्यमानपरिकरः मखः प्रववृते प्रवृत्तः
यत्र मखे विहन्यन्ते एभिरिति विघ्नाः प्रत्यूहाः घञर्थे कविधानम् इति कः क्रियाविघ्नाः अनुष्ठानविघातकाः राक्षसाः एव रक्षिणः रक्षकाः आसन्। अथ प्राचेतसोपज्ञम् रामायणमितस्ततः मैथिलेयौ कुशलवौ जगतुर्गुरुचोदितौ। अथेति अथ मैथिलेयौ मैथिलीतनयौ स्त्रीभ्यो ढक् कुशलवौ गुरुणा वाल्मीकिना चोदितौ प्रेरितौ सन्तौ प्राचेतसः वाल्मीकिः उपज्ञायते इति उपज्ञा आतश्चोपसर्गे इति कर्मण्यङ् प्रत्ययः प्राचेतसस्य उपज्ञा प्राचेतसोपज्ञम् प्राचेतसेन आदौ ज्ञातमित्यर्थः उपज्ञा ज्ञानमाद्यं स्यात् इत्यमरः उपज्ञोपक्रमं तदाद्याचिख्यासायाम् इति नपुंसकत्वम् अय्यते ज्ञायते अनेन इति अयनं रामस्य अयनं चरितं रामायणं रामायणाख्यं काव्यं पूर्वपदात् संज्ञायामगः इति णत्वम् उत्तरायणम् इतिवत् इतस्ततः जगतुः गायतेर्लिट्। वृत्तं रामस्य वाल्मीकेः कृतिस्तौ किन्नरस्वनौ किं तद्येन मनोहर्तुम् अलं स्यातां न शृण्वताम्। वृत्तमिति रामस्य वृत्तं वर्ण्यं वस्तु इति शेषः वाल्मीकेः कृतिः काव्यं गेयम् इति शेषः तौ कुशलवौ किन्नरस्वनौ किन्नरकण्ठौ गायकौ पुनरिति शेषः अत एव तत् किं येन निमित्तेन तौ शृण्वतां मनः हर्तुम् अलं शक्तौ न स्यातां सर्वं सरसम् इत्यर्थः। रूपे गीते च माधुर्यम् तयोस्तज्ञैर्निवेदितम् ददर्श सानुजो रामः शुश्राव च कुतूहली। रूप इति ते जानन्तीति तज्ञाः तैः तज्ञैः अभिज्ञैः निवेदितं तयोः कुशलवयोः रूपे आकारे गीते च माधुर्यं रामणीयकं सानुजः रामः कुतूहली सानन्दः सन् यथासङ्ख्यं ददर्श शुश्राव च। तद्गीतश्रवणैकाग्रा संसदश्रुमुखी बभौ हिमनिष्यन्दिनी प्रातः निर्वातेव वनस्थली। तदिति तयोः गीतश्रवणे एकाग्रा आसक्ता अश्रुमुखी आनन्दादिति भावः संसत् सभा प्रातः हिमनिष्यन्दिनी निर्वाता वातरहिता वनस्थली इव बभौ शुशुभे आनन्दपारवश्यात् निष्पन्दम् आस्ते इत्यर्थः। वयोवेशविसंवादि रामस्य च तयोस्तदा जनता प्रेक्ष्य सादृश्यम् नाक्षिकम्पं व्यतिष्ठत। वय इति जनता जनानां समूहः ग्रामजनबन्धुसहायेभ्यस्तल् इति तल् प्रत्ययः वयोवेशाभ्यामेव विसंवादि विलक्षणं तदा तयोः कुशलवयोः रामस्य च सादृश्यं प्रेक्ष्य नास्ति अक्षिकम्पः यस्मिन् कर्मणि तत् यथा तथा नयर्थस्य नशब्दस्य बहुव्रीहिः व्यतिष्ठत अतिष्ठत् समवप्रविभ्यः स्थः इत्यात्मनेपदं विस्मयात् अनिमिषम् अद्राक्षीत् इत्यर्थः। उभयोर्न तथा लोकः प्रावीण्येन विसिष्मिये नृपतेः प्रीतिदानेषु
वीतस्पृहतया यथा उभयोरिति लोकः जनः उभयोः कुमारयोः प्रावीण्येन नैपुण्येन तथा न विसिष्मिये न विस्मितवान् यथा नृपतेः प्रीतिदानेषु वीतस्पृहतया नैस्पृह्येण विसिष्मिये। गेये को नु विनेता वां कस्य चेयं कृतिः कवेः इति राज्ञा स्वयं पृष्टौ तौ वाल्मीकिमशंसताम्। गेय इति गेये गीते को नु वां युवयोः विनेता शिक्षकः नुशब्दः प्रश्ने नु पृच्छायां वितर्के च इत्यमरः इयं च कस्य कवेः कृतिः इति राज्ञा स्वयं पृष्टौ तौ कुशलवौ वाल्मीकिम् अशंसताम् उक्तवन्तौ विनेतारं कविञ्च इत्यर्थः। गेये केन विनीतो वाम् इति पाठे वाम् इति युष्मदर्थप्रतिपादकम् अव्ययं द्रष्टव्यं तथा च अयमर्थः केन पुंसा वाम् युवां गेये गीतविषये विनीतौ शिक्षितौ कर्मणि निष्ठाप्रत्ययः। अथ सावरजो रामः प्राचेतसमुपेयिवान् ऊरीकृत्यात्मनो देहं राज्यमस्मै न्यवेदयत्। अथेति अथ सावरजः रामः प्राचेतसं वाल्मीकिम् उपेयिवान् प्राप्तः सन् देहम् आत्मनः ऊरीकृत्य आत्मानं स्थापयित्वा इत्यर्थः। राज्यम् अस्मै प्राचेतसाय न्यवेदयत् समर्पितवान्। सतावाख्याय रामाय मैथिलेयौ तदात्मजौ कविः कारुणिको वव्रे सीतायाः सम्परिग्रहम्। स इति करुणाप्रयोजनम् अस्य कारुणिकः दयालुः प्रयोजनम् इति ठञ् स्याद्दयालुः कारुणिकः इत्यमरः। सः कविः रामाय तौ मैथिलेयौ तदात्मजौ रामसुतौ आख्याय सीतायाः सम्परिग्रहं स्वीकारं वव्रे ययाचे। तात शुद्धा समक्षं नः स्नुषाते जातवेदसी दौरात्म्याद्रक्षसस्तां तु नात्रत्याश्रद्दधुः प्रजाः। तातेति हे तात ते स्नुषा सीता नः अस्माकम् अक्षिणोः समीपं समक्षम् अव्ययीभावे शरत्प्रभृतिभ्यः इति समासान्तः टच् जातवेदसि वह्नौ शुद्धा नास्माकम् अविश्वासः इत्यर्थः। किन्तु रक्षसः रावणस्य दौरात्म्यात् अत्रत्याः प्रजाः तां न श्रद्दधुः न विशस्वसुः। तास्वचारित्रमुद्दिश्य प्रत्याययतु मैथिली ततः पुत्रवतीमेनां प्रतिपत्स्ये त्वदाज्ञया। ता इति मैथिली स्वचारित्रम् उद्दिश्य ताः प्रजाः प्रत्याययतु विश्वासयतु। विश्वासस्य बुद्धिरूपत्वात् नौ गमिरबोधने इति इणः गम्यादेशः नास्ति। ततः अनन्तरं पुत्रवतीम् एनां सीतां त्वदाज्ञया प्रतिपत्स्ये स्वीकरिष्ये इति प्रतिश्रुते राज्ञा जानकीमाश्रमान् मुनिः शिष्यैरानाययामास स्वसिद्धिं नियमैरिव। इति राज्ञा इति प्रतिश्रुते प्रतिज्ञाते सति मुनिः आश्रमात् जानकीं शिष्यैः प्रयोज्यैः स्वसिद्धिं स्वार्थसिद्धिं
नियमैः तपोभिरिव आनाययामास। अन्येद्युरथकाकुत्स्थः सन्निपात्य पुरौकसः कविमाह्वाययामास प्रस्तुतप्रतिपत्तये। अन्येद्युरिति अथ काकुत्स्थः रामः अन्येद्युः अन्यस्मिन् अहनि प्रस्तुतप्रतिपत्तये प्रकृतकार्यानुसन्धानाय पुरोकसः पौरान् सन्निपात्य मेलयित्वा कविं वाल्मीकिम् आह्वाययामास आकारयामास। स्वरसंस्कारवत्यासौ पुत्राभ्यामथ सीतया ऋचेवोदर्चिषं सूर्यं रामं मुनिरुपस्थितः। स्वरेति अथ स्वरः उदात्तादिः संस्कारः शब्दशुद्धिः तद्वत्या ऋचा सावित्र्या उदर्चिषं सूर्यमिव पुत्राभ्याम् उपलक्षितया सीतया करणेन उदर्चिषं रामम् असौ मुनिः उपस्थितः उपतस्थे। काषाय परिवीतेन स्वपदार्पितचक्षुषा अन्वमीयत शुद्धेति शान्तेन वपुषैव सा। काषायेति कषायेण रक्तं काषायं तेन रक्तं रागात् इत्यण् तेन परिवीतेन संवृतेन स्वपदार्पितचक्षुषा शान्तेन प्रसन्नेन वपुषैव सा सीता शुद्धा साध्वी इति अन्वमीयत अनुमिता। जनास्तदालोकपथात् प्रतिसंहृतचक्षुषः तस्थुस्ते वाङ्मुखाः सर्वे फलिता इव शालयः। जना इति तस्याः सीतायाः कर्मणः आलोकपथात् दर्शनमार्गात् प्रतिसंहृतचक्षुषः निवर्तितदृष्टयः सर्वे जनाः फलिताः शालयः इव अवाङ्मुखाः अवनतमुखाः तस्थुः। तां दृष्टिविषये भर्तुः मुनिरास्थितविष्टरः कुरु निःसंशयं वत्से स्ववृत्ते लोकमित्यशात्। तामिति आस्थितविष्टरः अधिष्ठितासनः मुनिः हे वत्से भर्तुः दृष्टिविषये समक्षं स्ववृत्ते स्वचरिते विषये लोकं निस्संशयं कुरु इति तां सीताम् अशात् शास्ति स्म। अथ वाल्मीकिशिष्येण पुण्यमावर्जितं पयः आचम्योदीरयामास सीता सत्यां सरस्वतीम्। अथेति अथ वाल्मीकिशिष्येण आवर्जितं दत्तं पुण्यं पयः आचम्य सीता सत्यां सरस्वतीं वाचम् उदीरयामास उच्चारयामास। वाङ्मनः कर्मभिः पत्यौ व्यभिचारो यथा न मे तथा विश्वम्भरे देवि मामन्तर्धातुमर्हसि। वाङ्मन इति वाङ्मनः कर्मभिः पत्यौ विषये मे व्यभिचारः स्खालित्यं न यथा नास्ति यदि तथा तर्हि विश्वं बिभर्तीति विश्वम्भरा भूमिः संज्ञायां भृतृ इत्यादिना खच् प्रत्ययः अरुर्द्विषत् इत्यादिना उमागमः। हे विश्वम्भरे देवि माम् अन्तर्धातुं गर्भे वासयितुम् अर्हसि। एवमुक्ते तया साध्व्या रन्ध्रात् सद्यो भवाद्भुवः शातः ह्रदमिव ज्योतिः
प्रभामण्डलमुद्ययौ। एवमिति साध्व्या पतिव्रतया तया सीतया एवम् उक्ते सति सद्योभवात् भुवः रन्ध्रात् शातह्रदं वैद्युतं ज्योतिः इव प्रभामण्डलम् उद्ययौ। तत्र नागफणोत्क्षिप्तसिंहासननिषेदुषी समुद्ररशना साक्षात् प्रादुरासीद्वसुन्धरा। तत्रेति तत्र प्रभामण्डले नागफणोत्क्षिप्ते सिंहासने निषेदुषी आसीना समुद्ररशना समुद्रमेखला साक्षात् वसूनि धारयतीति वसुन्धरा भूमिः खचिह्रस्वः इति ह्रस्वः प्रादुरासीत्। सा सीतामङ्कमारोप्य भर्तृप्रणिहिते क्षणाम् मामेति व्याहरत्येव तस्मिन् पातालमभ्यगात्। सेति सा वसुन्धरा भर्तरि प्रणिहितेक्षणां दत्तदृष्टिं सीताम् अङ्कम् आरोप्य तस्मिन् भर्तरि रामे मा इति मा हरेति व्याहरति वदत्येव व्याहरन्तम् अनादृत्य इत्यर्थः। षष्ठीचानादरे इति सप्तमी पातालम् अभ्यगात्। धरायां तस्य संरम्भम् सीता प्रत्यर्पणैषिणः गुरुर्विधिबलापेक्षी शमयामास धन्विनः। धरायामिति सीताप्रत्यर्पणम् इच्छतीति तथोक्तस्य धन्विनः आत्तधनुषः तस्य रामस्य धरायां विषये संरम्भं विधिबलापेक्षी दैवशक्तिदर्शी गुरुः ब्रह्मा शमयामास अवश्यंभावी विधिः इति भावः। ऋषीन् विसृज्य यज्ञान्ते सुहृदश्च पुरस्कृतान् रामः सीतागतं स्नेहम् निदधे तदपत्ययोः। ऋषीनिति रामः यज्ञान्ते पुरस्कृतान् पूजितान् ऋषीन् सुहृदश्च विसृज्य सीतागतं स्नेहं तदपत्ययोः कुशलवयोः निदधे। युधाजितश्च सन्देशात् सदेशं सिन्धुनामकम् ददौ दत्तप्रभावाय भरताय भृतप्रजः। युधाजित इति किञ्च भृतप्रजः सः रामः युधाजितः भरतमातुलस्य सन्देशात् सिन्धुनामकं देशं दत्तप्रभावाय दत्तैश्वर्याय रामेण इति शेषः भरताय ददौ। भरतस्तत्र गन्धर्वान् युधि निर्जित्य केवलम् आतोद्यं ग्राहयामास समत्याजयदायुधम्। भरत इति तत्र सिन्धुदेशे भरतोऽपि युधि गन्धर्वान् निर्जित्य केवलम् एकम् आतोद्यं वीणाम् ततं वीणादिकं वाद्यम् आनद्धं मुरजादिकं वंशादिकं तु सुषिरं कांस्यतालादिकं घनम् चतुर्विधमिदं वाद्यं वादित्रातोद्यनामकम् इत्यमरः। ग्राहयामास आयुधं समत्याजयत् त्याजितवान्। ग्रहित्यज्योः न्यन्तयोः द्विकर्मकत्वं नित्यमिति अनुसन्धेयम्। स तक्षपुष्कलौ पुत्रौ राजधान्योस्तदाख्ययोः अभिषिच्याभिषेकार्हौ रामान्तिकमगात् पुनः। स इति सः भरतः अभिषेकार्हौ तक्षपुष्कलौ नाम पुत्रौ तदाख्ययोः
तक्षपुष्कलाख्ययोः इत्यर्थः। पुष्कलं पुष्कलावत्यां, तक्षं तक्षशिलायाम् इति राजधान्योः नगर्योः अभिषिच्य पुनः रामान्तिकम् अगात्। अंगदं चन्द्रकेतुं च लक्ष्मणोऽप्यात्मसम्भवौ शासनाद्रघुनाथस्य चक्रे कारापथेश्वरौ। अंगदमिति लक्ष्मणोऽपि रघुनाथस्य रामस्य शासनात् अंगदं चन्द्रकेतुञ्च तदाख्यौ आत्मसम्भवौ पुत्रौ कारापथः नाम देशः तस्य ईश्वरौ चक्रे। इत्यारोपितपुत्रास्ते जननीनां जनेश्वराः भर्तृलोकप्रपन्नानां निवापान् विदधुः क्रमात्। इति आरोपितपुत्राः ते जनेश्वराः रामादयः भर्तृलोकप्रपन्नानां स्वर्यातानां जननीनां क्रमात् निवापान् श्राद्धादीन् विदधुः चक्रुः। उपेत्य मुनिवेशोऽथ कालः प्रोवाच राघवम् रहस्संवादिनौ पश्येत् आवाम्यस्तं त्यजेरिति। उपेत्येति अथ कालः अन्तकः मुनिवेशः सन् उपेत्य राघवं प्रोवाच किमित्याह रहसि एकान्ते संवादिनौ सम्भाषिणौ आवां यः पश्येत् रहस्यभङ्गं कुर्यात् इत्यर्थः तं त्यजेः इति। तथेति प्रतिपन्नाय विवृतात्मा नृपाय सः आचख्यौ दिवमध्यास्व शासनात् परमेष्ठिनः। तथेति सः कालः तथेति प्रतिपन्नाय नृपाय रामाय विवृतात्मा प्रकाशितनिजस्वरूपः सन् परमेष्ठिनः ब्रह्मणः शासनात् दिवम् अध्यास्व इति आचख्यौ। विद्वानपि तयोर्द्वास्थः समयं लक्ष्मणोऽभिनत् भीतो दुर्वाससशापात् रामसन्दर्शनार्थिनः। विद्वानिति द्वास्थः द्वारिनियुक्तः लक्ष्मणः विद्वानपि पूर्वश्लोकोक्तं जानन्नपि रामसन्दर्शनार्थिनः दुर्वाससः मुनेः शापात् भीतः सन् तयोः कालरामयोः समयं संवादम् अभिनत् बिभेद। स गत्वा सरयूतीरं देहत्यागेन योगवित् चकारावितथां भरातुः प्रतिज्ञां पूर्वजन्मनः। स इति योगवित् योगमार्गवेदी सः लक्ष्मणः सरयूतीरं गत्वा देहत्यागेन पूर्वजन्मनः भ्रातुः प्रतिज्ञाम् अवितथां सत्यां चकार। तस्मिन्नात्मचतुर्भागे प्राङ्नाकमधितस्थुषि राघवः शिथिलं तस्थौ भुवि धर्मस्त्रिपादिव। तस्मिन्निति चतुर्थः भागः चतुर्भागः संख्याशब्दस्य वृत्तिविषये पूरणार्थत्वं शतांशवत् आत्मचतुर्भागे तस्मिन् लक्ष्मणे प्राङ्नाकम् अधितस्थुषि पूर्वं स्वर्गं जग्मुषि सति राघवः रामः भुवि त्रिपात् धर्मः इव शिथिलं तस्थौ पादविकलो हि शिथिलं तिष्ठतीति भावः। त्रेतायां धर्मः त्रिपात् इत्याहुः। पादः चतुर्थांशः अङ्घ्रिश्च ध्वन्यते। पादारश्म्यङ्घ्रितुर्यांशाः इत्यमरः। त्रयः पादाः यस्य असौ त्रिपात् संख्यासु पूर्वस्य
इत्यकारलोपः समासान्तः। स निवेश्य कुशावत्याम् रिपुनागाङ्कुशम् कुशम् शरावत्याम् सताम् सूक्तैः जनिताश्रुलवम् लवम् उदक्प्रतस्थे स्थिरधीः सानुजोऽग्निपुरःसरः अन्वितः पतिवात्सल्यात् गृहवर्जमयोध्यया। स इति उदगिति च युग्मम् स्थिरधीः सः रामः रिपवः एव नागाः गजाः तेषाम् अंकुशम् निवारकम् कुशम् कुशावत्याम् पुर्याम् निवेश्य स्थापयित्वा सूक्तैः समीचीनवचनैः सताम् जनिताः अश्रुलवाः अश्रुलेशाः येन तम् लवम् लवाख्यम् पुत्रम् लवो लेशे विलासे च छेदने रामनन्दने इति विश्वः शरावत्याम् पुर्याम् शरादीनाम् च इति शरकुशशब्दयोः दीर्घः निवेश्य सानुजः अग्निपुरःसरः सन् पत्यौ भर्तरि वात्सल्यात् अनुरागात् गृहान् वर्जयित्वा गृहवर्जम् द्वितीयायाम् च इति नमुल् अयम् क्वचित् अपरीप्सायामपि इष्यते अनुदात्तम् पदम् एकवर्जम् इत्येकाचः शेषतया व्याख्यातत्वात् परीप्सा त्वरा अयोध्यया अन्वितः अनुगतः उदक् प्रतस्थे। जगृहुस्तस्य चित्तज्ञाः पदवीम् हरिराक्षसाः कदम्बमुकुलस्थूलैः अभिवृष्टाम् प्रजाश्रुभिः। जगृहुरिति चित्तज्ञाः हरिराक्षसाः कदम्बमुकुलस्थूलैः प्रजाश्रुभिः अभिवृष्टाम् तस्य रामस्य पदवीं मार्गं जगृहुः तेऽपि अनुजग्मुः इत्यर्थः। उपस्थितविमानेन तेन भक्तानुकम्पिना चक्रे त्रिदिवनिश्रेणिः सरयूरनुयायिनाम्। उपस्थितेति उपस्थितं प्राप्तं विमानं यस्य तेन भक्तान् अनुकम्पते इति भक्तानुकम्पिना तेन रामेण अनुयायिनां सरयूः त्रिदिवनिश्रेणिः स्वर्गाधिरोहणी चक्रे निश्रेणिस्त्वधिरोहणी इत्यमरः। यद्गोप्रतरकल्पोऽभूत् सम्मर्दस्तत्र मज्जताम् अतस्तदाख्यया तीर्थम् पावनम् भुवि पप्रथे। यदिति यद् यस्मात् तत्र सरैवां मज्जतां सम्मर्दः गोप्रतरः गोप्रतरणं तत्कल्पः अभूत् अतः तदाख्यया गोप्रतराख्यया पावनं शोधकं तीर्थं भुवि पप्रथे। स विभुर्विबुधांशेषु प्रतिपन्नात्ममूर्तिषु त्रिदशीभूतपौराणाम् स्वर्गान्तरमकल्पयत्। स इति विभुः प्रभुः सः रामः विबुधानाम् अंशेषु सुग्रीवादिषु प्रतिपन्नात्ममूर्तिषु सत्सु त्रिदशीभूताः देवभुवनं गताः ये पौराः तेषां नूतनसुराणां स्वर्गान्तरम् अकल्पयत्। निर्वर्त्यैवं दशमुखशिरश्छेदकार्यं सुराणाम् विश्वक्सेनस्वतनुमविशत् सर्वलोकप्रतिष्ठाम् लङ्कानाथं पवनतनयं चोभयं स्थापयित्वा कीर्तिस्तम्भद्वयमिव गिरौ दक्षिणे चोत्तरे च। निर्वर्त्येति विश्वक्सेनः विष्णुः एवं सुराणां
दशमुखशिरश्छेदकार्यं निर्वर्त्य निष्पाद्य लङ्कानाथं विभीषणं पवनतनयं हनूमन्तं च उभयं कीर्तिस्तम्भद्वयमिव दक्षिणे गिरौ चित्रकूटे च उत्तरे गिरौ हिमवति च स्थापयित्वा सर्वलोकप्रतिष्ठां सर्वलोकाश्रयभूतां स्वतनुं स्वमूर्तिम् अविशत् इति महामहोपाध्याय कोलाचल मल्लिनाथ सूरि विरचितया संजीविनी समाख्यया व्याख्यया समेतः महाकविश्री कालिदासकृतौ रघुवंशे महाकाव्ये श्रीरामस्वर्गारोहणो नाम 15 सर्गः।